भंगांग पंचन दोत्कला लघुतामिमां त्यक्त्वा कथय, लघुतामिमां त्यक्त्वा कथय मम भारतम, मम भारतम। एवं कथते अहम भारतीयोस्मि भारते निवसामि यत्र कुत्रापि पश्चात् तावत् पंचनदीयोस्मि सर्वप्रथमं भारतीयोस्मि। मम गुर्जरासम केरला बंगांग पंचन दोत्कला लघुतामिमां त्यक्त्वा कथय मम भारतम, मम भारतम। औदीच्य दक्षिणयोः कथा, औदीच्य दक्षिणयोः कथा द्रविणार्य संकलनावृथा, औदीच्य दक्षिणयोः कथा द्रविणार्य संकलनावृथा दुर्मतिमिमामपहाय वद, दुर्मतिमिमामपहाय वद मम भारतम, मम भारतम। दुर्मतिमिमामपहाय वद मम भारतम, मम भारतम। बृहदीश्वरः काशीश्वरः, बृहदीश्वरः काशीश्वरः सोमेश्वरो रामेश्वरः, सोमेश्वरो रामेश्वरः विलसन्ति यत्र तदेव भो मम भारतम, मम भारतम। बृहदीश्वरः काशीश्वरः सोमेश्वरो रामेश्वरः विलसन्ति यत्र तदेव भो मम भारतम, मम भारतम, मम भारतम, मम भारतम। अभिराज कविवर गीतिका, अभिराज कविवर गीतिका नेयं मृगस्य मरीचिका, अभिराज कविवर गीतिका नेयं मृगस्य मरीचिका अनुभूय तृप्तिमतः कथय, अनुभूय तृप्तिमतः कथय मम भारतम, मम भारतम। अनुभूय तृप्तिमतः कथय मम भारतम, मम भारतम, मम भारतम, मम भारतम, मम भारतम, मम भारतम। डॉक्टर साहब प्रणाम कर रही हैं ये आपकी भाभी जी। भैया आप सबको वैसा प्रणाम करता हूँ, आप सबको प्रणाम करता हूँ और इस बच्चे को हार्दिक आशीर्वाद कि आज ये समारोह हो रहा है और मैं सर्वात्मना आप सबके साथ हूँ। आगे बढ़ाइए। अनेकशः धन्यवादाः सप्रश्रयं प्रणामाश्च। इतः परं येभ्यः अहं काव्यविद्यामध्यागमं तादृशाः मदीयाः गुरवः नाम प्रार्थ्यन्ते एकेन श्लोकेन। पासो भवन् निज चतुर्दश नाट्य सिद्धः, पासो भवन् निज चतुर्दश नाट्य सिद्धः श्रीकंठ एष च नवोत्तर वृत्त शक्तः, श्रीकंठ एष च नवोत्तर वृत्त शक्तः सप्तोत्तरे च यतते कवि कालिदासः, सप्तोत्तरे च यतते कवि कालिदासः यस्यामृतस्य कवितां सकृदेव श्रुत्वा, यस्यामृतस्य कवितां सकृदेव श्रुत्वा। तादृशाः अस्माकं विद्यागुरवः मान्यः श्री डॉक्टर अमृतलाल भोगायता महाभागाः, तानहं सप्रश्रयं प्रणाममनुरुन्धे। अत्रागत्य स्वकीयां कवितां श्रावयन्तु, अस्मान् अनुगृह्णन्तु च मान्याः पंडिताः। भवानी शंकर वंदे श्रद्धा विश्वास रूपिणौ याभ्यां विना न पश्यन्ते सिद्धाः स्वान्तस्थमीश्वरम्। काव्यकला कलिकैकार्क प्राप्ति कुशल मधुरा मधुकराणां तत्र भवतां पद्मश्री डॉक्टर रमाकांत शुक्ल महोदयानां जन्मदिने तेषां चरणयोः विलसन्तु मे नतीनां ततयः
मान्याः तत्र भवन्तः अधुनैव येषाम् अस्माभिः काव्यश्रवणं कृतं ते अस्माकं अन्योक्ति काव्यरचना याः कृते ते अस्माकं मार्गदर्शकाः सन्ति, आदर्शभूताः सन्ति। मान्यः अभिनव राजेन्दु महोदयः गुरवः अपि मया सादरं नमस्क्रियन्ते। अन्ये च ये विद्वांसः कवयः अत्र उपस्थिताः सन्ति ते समेपि सारस्वताः कवयः नमस्क्रियन्ते। एवञ्च अभिनवाः सहदेवादयः वत्सराजादयः ये अस्मिन्नेव अध्वनि प्रवृत्ताः सन्ति तेपि सादरं नमो वाग्भिः सभाज्यन्ते। मदीयोऽयम् अद्य धन्यता दिवसः, यतोहि अद्य मया अवसरः लब्धः मान्यानां कृते आदौ पद्यद्वयं प्रस्तौमि। पद्मश्री सामान्या भवति, सा तु दिवसं यावत् प्रसन्ना भवति, रात्रौ तस्याः मुखं मलिनी भवति। परन्तु एतत् दुःखं दूरीकर्तुं मान्यानां शुक्ला महोदयानां चरणम् अवाप्ता पद्मश्री नितान्तं प्रसन्ना सञ्जाता। अतः एतद् विषयं स्वीकृत्य पद्यद्वयं पद्मालया श्रीर्दिनये वरम्या रात्रौ तु तस्या मलिना मुखश्रीः शुक्ला रमाकान्त रमा प्रसन्ना यतो रमाकान्त यथार्थ संज्ञः शुक्ला रमाकान्त गुरो नमस्ते देवी गिरा संस्कृति रक्षकाय स्वास्थ्यं दृढं स्वस्थ मनोबलं च दीर्घं तथायुर्भगवान् विदद्यात्। अग्रे काश्चन अन्योक्तयः मया प्रस्तूयन्ते। अत्र अन्योक्तीनां कवयः मर्मज्ञाः सन्ति, अतः मया अयम् अवसरः लब्धः। क्षारार्णवे कुम्भज पीतमुक्ते दीर्घेण किं वाडव जीवितेन भूतेन हव्येन हुताशनस्य यज्जीवितं जीवितमेव मन्ये यज्जीवितं जीवितमेव मन्ये। ततः सागरस्य कृते सागरस्य मेघः शिष्यः, अतः गुरुभिः शिष्यः अपि सम्यक् निवेदनीयः। पूर्णः शुचित्वं गहनो गभीरः परन्तु वार्धे वद शिष्य एषः परन्तु वार्धे वद शिष्य एषः उच्छृङ्खलोब्धः कृतकृष्णकायः सहोदकश्चेद् विनयोऽपि दत्तः सहोदकश्चेद् विनयोऽपि दत्तः। ततः अग्निम् आश्रित्य एकं पद्यं तेजीयसां त्वं प्रथमोऽसि वह्ने पवित्रता ते परमा परन्तु तेजीयसां त्वं प्रथमोऽसि वह्ने पवित्रता ते परमा परन्तु त्वं हव्यभुक्सन्नपि सर्वभुक् त्वमूर्ध्वगामी किमु कृष्णवर्त्मा त्वमूर्ध्वगामी किमु कृष्णवर्त्मा। इक्षुदण्डमाश्रित्य एकान्योक्ति इक्षो प्रियो मे त्वमसीति वच्मि इक्षो प्रियो मे त्वमसीति वच्मि न चिन्तयेर्मे वचनं विरुद्धं न चिन्तयेर्मे वचनं विरुद्धं रसान्वितस्त्वं सरलस्तथापि रसान्वितस्त्वं सरलस्तथापि किं ग्रन्थियुक्तो वद युक्तमेतत् किं ग्रन्थियुक्तो वद युक्तमेतत्। राहुमाश्रित्य राहो अहो त्वं जठरेण हीनः राहो अहो त्वं जठरेण हीनः तथापि चन्द्रं सवितारमत्र तथापि चन्द्रं सवितारमत्र जगत्प्रकाशं ग्रससे किमर्थं त्वं घस्मरो
त्वं गस्मरो जाल्मजनोऽपि नासि त्वं गस्मरो जाल्मजनोऽपि नासि। भगवान कृष्णमाश्रित्य पंचजनस्य प्राणानां हरणं कृतवान् स्वयं। पंचजनस्य प्राणानां हरणं कृतवान् स्वयं। को न पुण्यस्ततः कस्मात् पूर्यन्ते प्राणवायवः। को न पुण्यस्ततः कस्मात् पूर्यन्ते प्राणवायवः। छन्दः शास्त्र नमस्तुभ्यं यत्र चित्रं विलोक्यते सारल्ये लघुता दृष्टा कौटिल्ये गुरुता तथा। सारल्ये लघुता दृष्टा कौटिल्ये गुरुता तथा। फणिन् फणं सर्पमाश्रित्य फणिन् फणं दर्शयसीत्य काण्डे तद्दर्शनेनैव बुधाश्रमेण त्वन्निर्विशत्वं विदितं जनानां जातं यतस्ते गमनं शिवं स्यात्। जातं यतस्ते गमने शिवं स्यात्। काकमाश्रित्य एकान्योक्ति कार्कश्यं जगताखिलं तव गिरि न्यासीकृतं केन कृतं रूपं कज्जलकृष्णता परिभवे शक्तं तमो मंडितम्। एवं सत्यपि काक ते गुणयुगं यावद्युगं दास्यता आद्योऽयं परपोत पोषण भवः। आद्योऽयं परपोत पोषण भवः। संघेसनं चापरः संघेसनं चापरः। काकानां गुणद्वयम् अतीव निर्मलं। ते संघभोजनं कुर्वन्ति पुनश्च पिकानां पोषणं कुर्वन्ति। सर्पः पुष्ट्यर्थं पवनश्च मंडनमहो मौलौ महार्घो मणिः। पुष्ट्यर्थं पवनश्च मंडनमहो मौलौ महार्घो मणिः। नो पत्रं डयनं विपादचलनं त्यागस्त्वचो निर्ममः। सर्वं तेनुपमं परन्तु फणवन् सर्वं तेनुपमं परन्तु फणवन् संप्राप्य तं शंकरं त्वं कस्यापि कदापि नो समभवः। त्वं कस्यापि कदापि नो समभवः। सेवाकरः शंकरः त्वं कस्यापि कदापि नो समभवः। सेवाकरः शंकरः। मान्याः सर्वेपि नमस्क्रियन्ते। अवसरोऽयं मह्यं प्रदत्तः तदर्थम् एके धन्यवादाः पाठ्यन्ते। एवं च मान्येभ्यः जन्मदिनस्य नैकाः शुभकामनाः तथा च तेषां चरणयोः नैके प्रणामाः विलसन्तु। नमो नमः। सप्रश्रयं धन्यवादाः प्रणामाश्च। इतः परं प्राच्ये नवे वा कविता प्रकारे सरस्वती हर्षवती वयस्य प्राच्ये नवे वा कविता प्रकारे सरस्वती हर्षवती वयस्य तं हर्षदेवं कविराजिदेवम् अथाह्वये काव्य रसार्थ विज्ञं। मान्यः प्रोफेसर डॉक्टर हर्षदेव माधव महाभागाः तानहं सप्रश्रयमनुरुन्धे अत्रागत्य कवितां श्रावयन्तु इति। मान्याः विद्वांसः। श्रोतुं न शक्यते, कदाचित् ध्वनियन्त्रं पिहितं स्यादिति मन्ये। अत्र तु श्रूयते। हाँ, तथा भवतु। अथ कदाचित् श्रोष्यते।
आवाज कम हो रही है। अरे ठीक कर रहे। वो लड़का कहाँ है जो? अच्छा ये है। गुरुजनों को प्रणाम सभी को। गुरुदेव जन्मदिन की बहुत बहुत शुभकामनाएं। बहुत बहुत धन्यवाद धन्यवाद अनुग्रहीतोस्मि। आपका नाम तो अभी अभिराज जी ले रहे थे। अरे वो तो आप सभी का तो मैं शिष्य हूं। वैसे मेरे लिए तीन आदर्श पुरुष है, आप, अभिराज जी और राधा वल्लभ जी। पढ़ के सुनाओगे क्या? मैं पन्ना निकाल लो जहां सुनाना है। कस्य क्रमः अधुना? भवताम भवतामेव क्रमः इदानीं मान्यः। अच्छा, सर्वेभ्यो गुरुजनेभ्यः प्रणम्यते। एकः श्लोकः गुरुवर्याय। अजात शत्रुः सरलः प्रसन्नः, वैतालिको भारत गान गायकः, ज्येष्ठश्च प्रेष्ठ सुरवाचिकान्तः, श्रीमान रमाकांत कबीर वरेण्यः। प्रणम्यते। स्त्री पुरुषोक्ति गजल काव्यम। अत्र शत्रु प्रत्यये मया परिवर्तनशील रदीफ काफिया प्रयोगः कृतः भुजंग प्रयात छंदसि। मृजामो वयं किं लिखन्तः लिखन्त्यः, मृजामो वयं किं लिखन्तः लिखन्त्यः, सदा विस्मरामः स्मरन्तः स्मरन्त्यः, रुदन्तो रुदत्यः स्मरामः सदैव, गता ये गताया असन्तः असन्त्यः। उनको हम रोते रोते याद करते हैं जो हंसते हंसते चले गए। रुदन्तो रुदत्यः स्मरामः सदैव, गता ये गताया असन्तः असन्त्यः, वदिष्यन्ति शब्दा अपूर्णां कथां नः, वयं मूक भावा लिखन्तः लिखन्त्यः। गृहं नास्ति गन्तव्यस्थानं सुदूरे, स्वयात्रां त्यजामः चलन्त्यः चलन्तः चलन्त्यः। छलान्येव धर्मस्य तीर्थेषु दृष्ट्वा, छलान्येव धर्मस्य तीर्थेषु दृष्ट्वा, गता नास्तिकत्वं नमन्तः नमन्त्यः। प्रवत्स्याम एव कथंचित् विनोक्त्या, वयं साधयामो वसन्तः वसन्त्यः। हम बसते बसते ही तो चले जाते हैं। प्रवत्स्याम एवं कथंचित् विनोक्त्या, वयं साधयामो वसन्तः वसन्त्यः। स्ववेरेण गात्राणि काष्ठानि कृत्वा, ज्वलन्त्येव नु ते ता दहन्तः दहन्त्यः। न पुंस्त्वं न स्त्रीत्वं न हर्ष स्वजाते है। आज की जो सभ्यता है वो इस तरह की है, पुरुष और स्त्री का कोई भेद नहीं रहा है। न पुंस्त्वम न स्त्रीत्वम न हर्ष स्वजाते, अपनी जाति का कोई आनंद नहीं है। पुरुष को पुरुष का आनंद नहीं है। पुरुष स्त्रीण बनते जाते हैं, स्त्रियां पुरुष जैसी बनती जा रही है। न पुंस्त्वम न स्त्रीत्वम न हर्ष स्वजाते, वसन्ते न सन्ति स्वसन्तः स्वसन्तः स्वसन्त्यः। न पुंस्त्वम न स्त्रीत्वम न हर्ष स्वजाते, वसन्ते न सन्ति स्वसन्तः स्वसन्त्यः। जले संगमः काष्ठयोर्वा वियोगः, जले संगमः काष्ठयोर्वा वियोगः, वियुक्ता भवामो मिलन्तः मिलन्त्यः। सभी गुरुजनों को मेरा एक अनुग्रह है कि इस कविता को आप भी आगे बढ़ाइए। ये गजल है, हमें एक दीर्घ गजल लिखनी है। सभी को मैं प्रार्थना करता हूं
एक दूसरी छोटी सी गजल मैं पढ़ के मेरी बात पूरी करता हूं। अनुज्ञा है ना भाई? हाँ गुरु जी। अच्छा, शकारस्य गजल गीति। संस्कृते शकारस्य पात्रम अतीव विलक्षणं वर्तते। सह दन्त्य सकारस्य स्थाने सदैव तालव्य शकारस्य उच्चारणं करोति। अयं भाषा प्रयोगः मया गजल काव्ये विहितः। अत्र सवया छन्दोलये गजल गीतिः वर्तते। धावसि यासि च शभयं श्वसिसि कुत्र गमिष्यसि वसन्तशेणे मुक्तमयूरी त्वं यमराज्यं स्वयं वदिष्यसि वसन्तशेणे स्वा इव हरिणीं त्वां च कपूतिं बिडाल इव गृह्णामि शवेगम् अबले हरामि शीघ्रम् अवशिके किं नु करिष्यसि वसन्तशेणे अस्निह्यत कुन्त्यां कंशो वा। जो शकार का पात्र है वो सभी पात्रों को उलट सुलट कर देता है। अस्निह्यत कुन्त्यां कंशो वा रामो द्रौपद्याम अस्निह्यत तथैव स्निह्ये मधुरान् शब्दान् त्वमपि वदिष्यसि वसन्तशेणे वर्धयन्ति कामं मे बदनं कथम मन्मथम विवर्धयन्ति। शकार को ये दूसरी आदत है कि एक ही शब्द का वो पर्याय शब्द देता रहता है। वर्धयन्ति कामं मे मदनम कथम मन्मथम विवर्धयन्ति गच्छसि भवभीता भयभीता त्वं नूनं प्रिया भविष्यसि वसन्तशेणे तिमिरं खादति ग्रसति च तिमिरं निगीलति तिमिरं भुङ्क्ते तिमिरं नष्टा तिमिरे तिमिरं वासु कथं तरिष्यसि वसन्तशेणे मूलक वेशी वर्ण खड्गो निशत तीक्ष्ण चंद्र मस्तकम छिन्नति राहु। यहाँ भी ये जो है मीत है वो उल्टा हो गया है। राहु है वो चंद्र का मस्तक काट देता है या तो चंद्र राहु का मस्तक काट देता है। मूलक पेशी वर्ण खड्गो निशित तीक्ष्ण चंद्र मस्तकम छिन्नति राहु तथा रोदनम त्वमपि करिष्यसि वसन्तशेणे छुरिका हस्त काम शौनिक कुक्कुटमिव मां करोति सददा। छुरिका हस्त काम शौनिक कुक्कुटमिव मां करोति सतदा ज्वलिष्यामि रागाग्नौ गणिते त्वमपि मरिष्यसि वसन्तशेणे। सर्वेभ्यो नमो नमः। धन्यवादः सप्रश्रयं प्रणामाश्च। इतः परं साक्षात् मम एव क्रमः वर्तते। तर्हि बहुकालं न नेष्यामि, अल्पं कालमेव नीत्वा ये किञ्चित् श्रावयामि। तर्हि प्रणतजनचमूनां कामना कल्पवृक्षा दुरितदलन दक्षा दिव्य त्रैलोक्य रक्षा नगपति तनयायाः कान्तिवल्गत् सुपक्षा मम भव भय भक्षा सन्तु देव्याः कटाक्षा। मम भव भय भक्षा सन्तु देव्याः कटाक्षा इति देवी स्तुतिं कृत्वा आदौ हि अभिनन्दनपद्यानि यथा रचितानि सन्ति। स्वीयां कथां वीक्ष्य हतव्यथां च यन्नाटके माघवनि स्थितोऽयं शिरो विधुन्वन् दैताङ्कमद्यात् समुत्थितः पंडितराजिराजः पंडितराजीयं ग्रन्थः वर्तते गुरुणा। सभाजिताय त्रिदशाधिपेन श्रीकालिदासादि कवीन्द्र मुख्या दिव्यां रमाकान्त कृतिं विलोक्य सर्वे भवन्मस्तकदत्तहस्ता न्याये न्याय नये श्रुतिमुखे सद्दर्शने पद्मश्री प्रथितस्य सर्व विषये पाण्डित्यमुजृम्भते तस्मै काव्य कलापकलने लीला भृते यद्भुते प्राकट्योत्सव मंगले बहुविधं वर्धापनं दीयते। इतः परम अन्योक्ति त्रितयं निवेद्य अन्योक्तिः वर्तते यथा दिवं गते दिव्य दिवाकरेस्मिन् विधौ च कष्टं विधिना विलुप्ते
विधिना विलुप्ते शपन्ति हा विश्वतमो विनष्टुम, शपन्ति हा विश्वतमो विनष्टुम, तारागणानो गणिता कदाचित, तारागणानो गणिता कदाचित। गुण प्रभावाद गगने तरन्तः, गुण प्रभावाद गगने तरन्तः, कुर्वन्ति शब्दं खलु ये पतंगाः, कुर्वन्ति शब्दं खलु ये पतंगाः, जानन्ति नोयं हि गुणो हि तेषां, जानन्ति नोयं हि गुणो हि तेषां, पाताय घाताय भविष्यति, पाताय घाताय भविष्यति। आदौ कोमलतां कठोर कमठो यत्नैर्दृढैः प्रापितः, आदौ कोमलतां कठोर कमठो यत्नैर्दृढैः प्रापितः, स्निग्धैः घासचयैः पुनः पुनरसौ नंदी समानंदितः, स्निग्धैः घासचयैः पुनः पुनरसौ श्रृंगी समानंदितः, सर्पोऽयं कुटिलो मया सरभसं दुग्धेन मुग्धीकृतः, सर्पोऽयं कुटिलो मया सरभसं दुग्धेन मुग्धीकृतः, भो शंभो तव दर्शनाय कतिनः साध्या प्रसाद्या गणाः, भो शंभो तव दर्शनाय कतिनः साध्या प्रसाद्या गणाः इति श्लोकद्वयमेव उक्त्वा विरमामि। शृङ्गारोक्तयः। शीतर्तु शीतं त्वपकर्तुमेकं, शीतर्तु शीतं त्वपकर्तुमेकं, अन्यच्च वर्षर्तु तपोपहर्तुं, अन्यच्च वर्षर्तु तमोपहर्तुं, शिष्टं वसन्तोत्सव हेतुभूतं, शिष्टं वसन्तोत्सव हेतुभूतं, गौर्यर्थमक्षित्रयवान् पुरारिः, गौर्यर्थमक्षित्रयवान् पुरारिः। नेत्रे नेत्रयुगे कृते कृतकृतज्ञानं भवेन्निष्कृतं, नेत्रे नेत्रयुगे कृते कृतकृतज्ञानं भवेन्निष्कृतं, पाणौ पाणितले मले च विहिते वाणी पराणीयते, पाणौ पाणितले मले च विहिते वाणी पराणीयते, अंगे नंग तरंग भंग रचना स्वंगे समालंबिते, अंगे नंग तरंग भंग रचना स्वंगे समालंबिते, लोकालोक रुचिस्ततः सपदि, लोकालोक रुचिस्ततश्च सहसा शोकायनो जायते, लोकालोक रुचिस्ततश्च सहसा शोकायनो जायते इत्येव उक्त्वा सरस्वतीमुपसंजीर्षे इत पंडितान् सर्वान् अपि विदुषः भूयः सप्रश्रयं प्रणमामि। गुरुजनेभ्यः भूयांसि जन्मदिनस्य अभिनन्दनानि प्रणाम पुरस्सराणि। इतः परं मया निवेद्यते कुशाग्र मणिकेताख्यं प्रख्यं निर्मिति निर्मितौ पंडितं तमहं श्लाघ्यं काव्यार्थमिह प्रार्थये। श्री कुशाग्र अनिकेत महाभागः। नमो नमः। प्रथमतः पद्मश्री सम्मान विभूषितानां भाति में भारतम इति विश्वविख्यात काव्यकर्तॄणां सृग्विणां पंडित रमाकांत शुक्ल महाभागानां जन्मदिवसोत्सवे सादरम् अभिनन्दनं व्याहरामि। अत्र अमेरिकायां न्यूयार्क नगरे अधुना मध्यरात्रिकालः समागतः, तथापि एका नर्मदा लहरी इति नाम्ना कविता रचिता मया पूर्वमेव, तस्याः कानिचित् पद्यानि अत्र प्रस्तौमि। आम्रकूटात् स्खलन्ती कटौ भारते लिङ्गकोटिं समर्च्य स्वकूलेषु या शम्भुपादाब्जरेणुं शिरोधारिणी पातु सावः सदा शर्मदा नर्मदा। नक्रचक्रालया मीनकूर्मालया नागकोकालया बाणलिङ्गालया भक्तिनीरालया सर्वतीर्थालया पातु सावः सदा शर्मदा नर्मदा। नीलवर्णा क्वचित् शुभ्रवर्णा क्वचित् धेमवर्णा क्वचित् ताम्रवर्णा क्वचित् विन्ध्यशैलाटवो कृष्णवर्णा क्वचित् पातु सावः सदा शर्मदा नर्मदा। सोमपानैषणा चेद्यदा जीवने नर्मदा तोय पीयूषमास्वादय स्वेद बिन्दूर्मिजाता हि या धूर्जटे पातु सावः सदा शर्मदा नर्मदा। नैव हे सोमकन्ये क्वचित् त्वत्समो भूतले मर्त्यलोकोपकारे क्षमः दर्शनात्ते फलं प्राप्यते यन्नरैर्गाङ्गतीर्थे तथा नो फलं मज्जताम्। वक्तुकामस्तवैश्वर्यगाथावलिं कोऽस्मि तीरे त्वदीये पुरा शङ्करः श्रीगुरोः पादपद्मं स्वकं लब्धवान् स्वत्प्रसादेतरं कारणं तत्र किम्।
चारु रूपे जगत्कूपमग्नो नरस्त्वत्कटाक्षाद्विरूपाक्ष लोके यदा देवभूपाल वृन्दैर्मुदा वन्द्यते ज्ञायते केन पानेन सिद्धं पदम् कृष्णकाकाभिरूपा तु मन्दाकिनी त्वत्तटे स्नातुमायाति गर्वं विना व्याधिबाधा विमुक्त्यै गिरौ निर्जने तां सभीतां विनीतां पुनीतां कुरु निर्मलं ते जलं नात्र मे संशयः सर्वदुर्वार भूभार संहारिणी दर्दुरैस्तूयमाने तटे हेलया शर्करे शङ्करत्वं यतस्तन्यते यक्ष गन्धर्व देवाङ्गना मन्दिरे कोटिकन्दर्प नृत्योत्सवानन्दिते ये रमन्ते सुरा देवी किं तैर्मम त्वां विना कोऽत्र जानाति दुःखं मरोः यद्विधे संसृतौ स्थाणुजं हीनजं स्पर्शमात्रेण लोकेषु सन्तापदम् नामृताद्वञ्चितं तत्तवालम्बनाद्वत्सले नर्मदे ते तटे कण्टकम् एकवारं मया बाल्यकाले तव स्पृष्टमेवाम्बुमातः विना श्रद्धया तत्कणे चेत् प्रसादस्तवासीत् तदा लोकोत्तरं मे भवेन्मङ्गलम् किं भयं मे यमात्मत्प्रतापाद्यदा बाणलिङ्गाभिधेयं शिलामण्डलं क्षिप्तमानन्दभावेन वीचौ मया लक्षरुद्राभिषेकं कृतः तत्क्षणे एवमेवार्पितं पूजनं नर्मदे त्वत्पदाम्भोजयुग्मे मया वाङ्मयं देहि सप्ताद्रिविन्ध्याद्रियोगात्मिकां स्वीयधारामिवेश्याच्युतैक्ये मतिं जन्म जन्मान्तरे यत्कृतं चाकृतं यन्न दत्तं हुतं वा समाराधितं तत्समस्तं क्षमस्व क्षमारूपिणी मां कुरुष्वत्वदीयं कृपाभाजनं मां कुरुष्वत्वदीयं कृपाभाजनम् एवं बहवो धन्यवादः। युष्मभ्यमपि धन्यवादाः साधुवादाश्च। इतः परं मनस्तोषाय जायन्ते भणितिर्यस्य मंजुला मनस्तोषाय जायन्ते भणितिर्यस्य मंजुला तमाह्वये बुधं मान्यं मनतोष भट्ट संज्ञकम्। मनतोष भट्टाचार्य महाभागाः उपस्थिताः सन्ति। तानहं सप्रश्रय मनोरुन्धे। मम ध्वनिः श्रूयते? श्रूयते आं शक्यते श्रूयते गुरुवर्य। पद्मश्री श्री रमाकांत शुक्ल महाभागानां शुभ जन्मदिनमुपलक्ष्य क्षमाययितो कविसङ्गश्चां लब्धावसर स्वरचितं काव्यमेकं पठामि। तत्रादौ प्रसङ्गात् त्रिभिः श्लोकैः किञ्चित् वक्तुमिच्छामि। काव्यगानां प्रभो भो तव जनि दिवसे श्री रमाकांत शुक्ल विष्णु ब्रह्मा महेश सहच गणगणै भैरवैर्लोकपालै देवैश्चान्यैर्मिलित्वा शुचिर शुभकरं चाशिषं सम्प्रदाय नित्यं कुर्वन्तु तुभ्यं शिवमतितरं येन शान्तिं लभेथा। कविर्नाहं देवा तदपि भवतां भो प्रणयिनां रसालापैर्मुग्धः सतसि भयहीनः विपटिषु रमाकान्तं शुक्लं पुनरपि पुनस्तं कविशुरं बूधं नत्ता जद्वा पठितमिह तच्चेच्छुतिसुखम्। समेषां प्रज्ञानं जनयति कथं हा नरगृहं चिरं चेष्टे लब्धुं यदि कविजनास्ते हि सुखिनः सदा मन्ये चाहं खलु दिवि सदा संसदि सुखं वसामि प्राहुतो मुनिभिरपि लब्धं न तपसा ततः काव्यम्। कविता शिरोनाम जे जथा मा जथा मम स्त्री ज्ञातं मया तमोया चलभाष जंत्रै वार्तं करोषि च मया कथनैर्न चेष्टां किं मन्नसे कुमतिमन् परिचारिकं मन् धर्मस्तथा भवति चेन् मरणं भवेन् मे। षट्ठं तवैव विदितं मधुमेह रोगिं वैद्येन मिष्टमशनं तव वारितन्तु वैजेन गुप्त विधिना खलु खादसि त्वं भ्रष्टो भवान् कथमहो त्वयि मे मतिष्य मम पुत्र। पूर्वं यदा हि भगवन् धनमल्पमात्रं वस्त्रं नवीनमथवा खलु काङ्क्षितं भो नो मे धनं भवति ते प्रददामि सद्यः संसार कार्यकरणे मम कष्टमेति। किं त्वं न निजस्य रुचिरं न करोषि तात कस्मात् तदा बहुधनं भवति व्यर्थं जानासि पाठचलनं भवति य दूरात् जाचे धुना ददच्च मे चलभाष जंत्रम्। मम कन्या मातासि मे भवति का मम रक्षयित्री
जावत् जथा जयी वदामि करोषि मातः एवं सदा सुमधुरेण वचनैः प्रीतस्तम मं तोषयन् प्रकुर्षे निज कार्य सिद्धम किंतु त्वयात्मदुहितु सुखदं कथंचित् कार्यं कदापि न कृतं जदुनाश काल प्राप्तः करोतु वरुणं मम मित्र वर्जं प्रज्ञं वराय विधिना दुहितु सुखार्थम मम बंधु मित्राणि बंधु सुसतिं प्रियबान्धवंश्च तक्ता समस्त विषयं भ्रमणं सुयोगं सर्वक्षणं निज गृहे वनिताश्रये त्वं धिक्तं जनं वससि दासजन प्रियाय एका रमा भवति ते वयसा प्रवीणा तन्नीच यौवनवती जतिषा भवेत् वा पत्नो भवेयुः अथवा मधुरा परस्त्री संगच्छते खलु विहाय गृहे स्थितो न मम माता साहं भवामि जननी मम पुत्र तुभ्यं किंचित शकं भवति नो रुचिरं झदेयं मन्ये शिशुस्तमधुनापि गतः प्रवीण क पृच्छति यः कुशलं वदने विना त्वां जीवामि पुत्र वदनं मधुरं विलोक्य चावाहनं तव मुखात् जननीति श्रुत्वा स्पृष्ट्वा पदं च नमनं तव सौख्यदायं मन्ये स्थितापि धरणी निवसामि नाकं मम पिता लोका वदन्ति सुतरां तव गौरवाख्यां नम्र सुधि परहितार्थ पर प्रशांत श्रुत्ता मनो भवति मे सरसं सहर्षं पुण्नाम दुर्गतिर्गतिर्न भवेत् ध्रुवं मे दृष्टा सुत प्रियमुखं जनक सुखी स्यात् दृष्टा सधर्म निरतं जनकस्तथैव दृष्टा सुतं सपितराभिमानशीलं शोकं पुनः समधिकं भवति पित्रो मम गुरु शिष्योसि मे प्रियतमस्तव धर्म निष्ठा देवार्चने च भजते स्तुते सुराणां वैकन्तिकं मतिमहं प्रविलोक्य नित्यं तुभ्यं शुभाशिषमः प्रददे सदाहं तन्त्रे स्मृतौ च निगमे च नये पुराणे निर्बाध पादचलनं भवतः सदा ते गोष्ठं विदं गुणवतं महतं कवीनां कव्यं प्रपट्ट लभतं सुतरां जशंसि अतः विरवामि सर्वेभ्यो विद्वद्भ्यो मम प्रणामः धन्यवादाः सप्रश्रय नमस्काराश्च इतः परं मया सत्काव्य सद्बोधित चित्त वृत्तिं समादधानं विदुषां वरेण्यम् अन्वर्थ संज्ञं हि सुबोध संज्ञं कविं विदं प्रश्रयतोऽनुरुद्धे डॉक्टर सुबोध कुमार महाभागाः उपस्थिताः किल तान् अहम् अनुरुन्धे श्रूयते वा श्रूयते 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 नमो नमः नमस्कारः शीतम मान्यः अक्षराणि स्पष्टानि न जायन्ते अतः यत्र कुत्रचित् सौकर्यं स्यात् तत्र ततः वदन्तु इति। छन्दः श्रूयते केवलं श्रूयते इति श्रूयते पद्यानि न श्रूयन्ते। पौषे शीतम् इदानीं शक्यते अधुना अधुना आगच्छति श्री छन्दसि छन्द तु कन्या एव धैन्या शैषा कन्या भूमौ जैषः भर्तास्ते ईशानः माँ कामाक्षा नील शीर्षे पूज्यास्ते वर्षं वर्षं मालिनी यथा
अतिशु ललित वेशाभूषण रत्नदाता सुमधुर कुसुम पूज्या सदैव स्मिताया विधि हरि हरिवंदिता शिवा नेत्रा लसतु लसतु कामाक्षा शुभे रत्नपीठे। कामाक्षायाः आशीर्वादैः भवेत् रामाकान्तः सुशोभितः शतवर्षाधिकं यावत् कुर्यात् संस्कृत सेवां नित्यं नित्यं। धन्यवादः। साधु। भवतामपि साधुवादः धन्यवादः। इतः परम् अतितरं कालरातिवहता साक्षात् मया प्रमोदाय प्रजायन्ते सुकुमारोक्तयः शुभाः यस्य तं पंडितं मान्यं प्रबोधं प्रार्थये बुधं। यस्य तं पंडितं मान्यं प्रबोधं प्रार्थये बुधं। डॉक्टर प्रमोद कुमार शर्मा महाभागाः प्रमोद कुमार शर्माणः तानहम् अनुरुन्धे उपस्थिताः सन्ति चेद् संयोजकमहाभागाः स्वागतं प्रमोद कुमार। सादरं वन्दे अत्र समुपस्थितानां महतां गुरूणां श्रीचरणेषु सादरं प्रणतिततयः मम विद्यन्ते। तत्रापि दृश्यन्ते सौभाग्यात् अत्र गुर्जरप्रान्तात् मम अस्मदीयाः पूज्याः माधव हर्षदेव महोदयाः एते महान्तः गुरवः। नमो नमः प्रमोद वर्या। सादरं सादरं प्रणमामि। अथ च माधव देशपांडे महोदयाः अस्माकम् एतेपि पूज्याः वरिष्ठाः गुरवः सदैव प्रेरयन्तः सन्ति अस्मान्। अथ च एतेषाम् उपलक्ष्ये जन्म दिवसोपलक्ष्ये अयं कविसमवायः समायोजितः। ते अस्माकं पूज्याः श्रीमन्तः गुरवः श्री रमाकान्त शुक्ल महोदयाः। अथ च अत्र अस्मिन् सत्रे ये काव्यपाठं कृतवन्तः अस्माकं समेपि आदरणीयाः कवयः तान् सर्वान् प्रणम्य अहमपि स्वकीयं काव्यपाठम् अत्र प्रस्तौमि। भगवान् श्रीकृष्णः मथुरा नगर्यां प्रासादे स्थितः। तत्रैव तन्मित्रम् उद्धवः समायाति। अथ च तम् उद्धवं स्वकीयं ब्रजस्मरणं प्रस्तौति। अथ च स्वप्रियायाः राधायाः सन्देशं दत्त्वा तम् उद्धवं ब्रजं प्रेषयति। गच्छन् सः उद्धवः गोकुलं प्राप्नोति। तत्र कथं सः तादृशं गोकुलस्य स्वरूपं पश्यति, मार्गे गत्वा किं किं शृणोति एतदेव किमपि लक्ष्यम् अभिलक्ष्य मया इदं काव्यपाठं प्रस्तूयते। साधु। भवतां सर्वेषां समक्षं शृण्वन्तु भवन्तः। मन्दाक्रान्तात् छन्दसि पद्यम् एतत् विरचितं मया। केका नादः श्रवण मधुरः श्रूयते गोकुलेऽस्मिन्। केका नादः श्रवण मधुरः श्रूयते गोकुलेऽस्मिन्। नव्यैर्वत्सैः सह सहचरैः नव्यैर्वत्सैः सह सहचरैः धेनवः सञ्चरन्ति। उच्चैः किञ्चित् विमल यमुना उच्चैः किञ्चित् विमल यमुना नीरमादाय शीतम्। मन्दं मन्दं नवजलधरो वर्षयन् सम्प्रयाति। वाह। संगुञ्जन्तः कुसुमरसपा संगुञ्जन्तः कुसुमरसपा षट्पदा वल्लरीषु।
दृश्यन्ते हो सुरभित फलाश्चाम्र वृक्षा विशाला सद्विप्राणां क्वचिदनुपमा श्रूयते वेदवाणी गोपाके चित् दधिकृतधरा यान्ति चायान्ति भूयः। पुनः अग्रे सः उद्धवः पश्यति तत्रैवैकं हरितकदली पादपैरावृतं तत् तत्रैवैकं हरितकदली पादपैरावृतं तत् नीलग्रीवप्रचुरचपलैः सेवितं यन्मयूरैः रक्तश्वेतैकमलकुसुमैः पूरितं स्वच्छतोऽयं प्रातः प्रातः कुसुमितसरो दृष्टवानोद्धवोऽसौ तस्यासन्नं नयनमधुरं माधवी पुष्पपूर्णं तत्रासन्नं नयनमधुरं माधवी पुष्पपूर्णं चम्पापुष्पैर्बहुधवलितं पूर्णचन्द्रस्वरूपम् शीतच्छायानवमुकुलितं गोपिकाराध्यमानं स्निग्धं स्तब्धं सखि परिवृतं कुञ्जमेकं ददर्श कुञ्जस्यान्तर्मृदुसुललिते पर्णशालानिकुञ्जे कुञ्जस्यान्तर्मृदुसुललिते पर्णशालानिकुञ्जे राधासख्यो रुचिरमनसा कृष्णसौन्दर्यचित्ता वार्ता गिरिधरवरं संस्मरन्त्यश्च काश्चित् वार्तालापे गिरिधरवरं संस्मरन्त्यश्च काचित् लग्ना काश्चित् ध्यविरलतया कृष्णचन्द्रस्य भक्तौ तल्लीनान्याः नटवरवपुः कीर्तने वाद्ययन्त्रैः तल्लीनान्या नटवरवपुः कीर्तने वाद्ययन्त्रैः प्रीत्याशक्ता यदुकुलवर प्रेम माधुर्य प्रीता काश्चित् सख्यः समधिकतया राधिकाराधनायां काश्चित् सख्यः समधिकतया राधिकाराधनायां प्राप्तस्नेहा विविध विधिर्दत्तचित्ता समासन् अत्रैवैषा प्रियतम मनो हारिणी शान्तचित्ता श्वेताब्जाभा जलधर रुचि प्रेममग्ना किशोरी मुग्धा राधा नयन सुखदं गोकुलेन्द्रं किशोरं मुग्धा राधा नयन सुखदं गोकुलेन्द्रं किशोरं मेघश्यामं कमलनयनं संस्मरन्ती वितस्थौ। अस्तु अन्याः अपि
भवन्ति कविताः अन्येऽपि सन्ति महान्तः कवयः, अतः सर्वेभ्यः अवसरः भवति। अहमत्रैव विरमामि। अत्र च सर्वेभ्यः ये आयोजकाः वर्तन्ते, वत्सराज वत्सदेशराज सदृशाः, अथ च सञ्चालकाः सन्ति जोशी महोदयाः, सर्वान् भवद्भ्यः सर्वेभ्यः धन्यवादान् वितीर्य, अथ च अत्र उपस्थिताः अस्माकं गुरवः, तान् सर्वान् प्रणम्य अहं विरमामि विस्तरात्। सर्वेभ्यो नमो नमः। भवद्भ्योऽपि नतिततयः धन्यवादाश्च। इतः परम् अन्तिमः कविः कश्चिद् अस्माकं वर्तन्ते। श्लोकसोमसुधासिक्तं तदा सत्कवितारतं विदुषामाश्रवं मान्यं सोमदत्ताख्यमाह्वये। विदुषामाश्रवं मान्यं सोमदत्ताख्यमाह्वये। तत्र भवतां डॉक्टर कृपाराम त्रिपाठी महाभागानामपि काव्यपाठम् एते एव विधास्यन्ति। ते कदाचित् अत्र योक्तुं समर्थाः न जाताः, अतः सोमदत्त शर्मा महाभागाः तान् अहम् अनुरोधे। सर्वेभ्यो नमो नमः। सम्मेलने समुपस्थितानां विज्ञजनानां, बुद्धानां, शुद्धानां, गुणगौरवयुक्तानां, सुप्रतिष्ठितानां, सृष्टिश्रेष्ठानां, अतिज्येष्ठानां, सरस्वती वैभव युक्तवरिष्ठानां, पदप्रमाणज्ञानां पादयो वन्दकवेस्य मनसा वाचा कर्मणा वन्दनम्। अद्य विदुषां वन्दनीयस्य गुरुवरस्य डॉक्टर श्री रमाकांत शुक्ल महोदयस्य शुभजन्मावसरे अहम् एकं गीतं स्वरचितं स्तौमि। यदि अज्ञानात् नवधानात् वा कापि त्रुटिरभवत् तदा विद्वांसः क्षमादानं दास्यन्ति। सर्वेभ्यो नमो नमः। जन्मना शुभकामना, जन्मना शुभकामना, जन्मना शुभकामना, जन्मना शुभकामना। धन्य श्री शुक्लो उपाधि विभूषित, धन्य श्री शुक्लो उपाधि विभूषित, पद्मश्री चो उपाधि विभूषित, धन्या प्रस्तावना। जन्मना शुभकामना, जन्मना शुभकामना, जन्मना शुभकामना। भारत भूमि किरीट पदाभा, संस्कृत साहित्य प्रकृष्ट आभा। रचना विरचना रचना तारा, दिव्यतायाश्च दिव्याकार। विज्ञेषु नाम्नि प्रथमा हि चर्चा, संगोष्ठी मध्ये भवतो हि चर्चा। विज्ञेषु नाम्नि प्रथमा हि चर्चा, संगोष्ठी मध्ये भवतो हि चर्चा। काव्यश्च प्रस्तावना, काव्यश्च उत्भावना। जन्मना शुभकामना, जन्मना शुभकामना। ज्ञाने विज्ञाने गाने अनूप, ताने विताने माने अनूप। ज्ञाने अनूप, ताने विताने माने अनूप। मति विशिष्ट बालानां सदा हितकारी, बालानां सदा हितकारी। संस्कृत भाषा शतबलधारी, संस्कृत भाषा शतबलधारी। बालेषु कृपा भावना, बालेषु कृपा भावना। जन्मना शुभकामना, जन्मना शुभकामना। गुरुवरेषु चोत्तमा कीर्ति, विज्ञजनेषु ख्याता वृत्ति।
धन्यो धराधाम यत्र जन्म देव भाषाया पुनर्नव जन्म। देशे विदेशे चलती यशोही, देशे विदेशे चलती यशोही, संस्कृत वाणी वाग बशाही, संस्कृत वाणी वाग बशाही, धारणे प्रबल धारणा, जन्मन शुभकामना, जन्मन शुभकामना, जन्मन शुभकामना। धन्य श्री शुक्लोपाधि विभूषित, पद्मश्री चौपाधि विभूषित, धन्य प्रस्तावना, जन्मन शुभकामना, जन्मन शुभकामना, जन्मन शुभकामना। ओम दत्त शर्मा क्या नहीं न, दत्त शर्मा सुख्या नहीं न, गुणाम कृपातो भवति प्रवीण, बारंबारं प्रणमन् साई, स्वास्थ्य संपन्न या पुरोर्वै, स्थापि पर्यन्तं जीवन वरं हि, वेद बाधां विना वरो हि, मनसा इयं कामना, मनसा इयं कामना, जन्मन शुभकामना, जन्मन शुभकामना। धन्य श्री शुक्लोपाधि विभूषित, पद्मश्री चौपाधि विभूषित, धन्य प्रस्तावना, जन्मन शुभकामना, जन्मन शुभकामना, जन्मन शुभकामना। श्रेभ्यो गुरुवरेभ्यो पुनः पुनः प्रणमामि। सप्रश्रयं धन्यवादः भवतामपि। इतः परं साक्षादहं येषां प्राकट्योत्सवः वर्तते तान् गुरुजनान् डॉक्टर श्री रमाकान्त शुक्ल महाभागान् गुरुन् निवेदयामि यद् गरीयसीः आशिषः यच्छन्तु अस्मभ्यम् इति प्रासंगिक उद्बोधनार्थं च मान्यान् गुरुवर्यान् अहं निवेदयामि। मान्याः समयस्तु पूर्णतां याति। अध्यक्ष पादेभ्यः आचार्य सुरेंद्र मोहन मिश्र महाभागेभ्यः, उद्घाटन कर्तृभ्यः आचार्य देशपांडे महोदयेभ्यः, सारस्वतातिथिभ्यः आचार्य महामहोपाध्याय केशवराम शर्मभ्यः, अद्य संपूर्णेऽपि विश्वे अभिराज इत्युक्ते एव सादरं साक्षात्क्रियमाणाः विश्वविश्रुताः युग महाकवयः, युग कथाकाराः, युगोपन्यासकाराः, युगलोक गीतिकाराः, अस्मादृशेषु कविषु नितरां स्नेहादरं प्रयच्छन्तः अभिराज राजेंद्र मिश्र महोदयेभ्यः पुनश्च छंदोबद्धया छंदो विमुक्तया वैदेशिक छंदोभिः भारतीयतया आत्मानं प्रकटयन्तः श्री हर्षदेव माधव महोदयाः प्रौढ़ि प्रकर्षेण
नित्यमेव फेसबुक माध्यमेन स्वकाव्यं प्रस्तुवन्तः महाकवयः आचार्य मंतोष भट्टाचार्य महोदयाः श्री कृष्ण राधात्मकं काव्यं प्रस्तूय सर्वेषामपि चेतस्सु आनंद धारां प्रवाहयन्तः आचार्य प्रमोद कुमार शर्माणः कामरूपात् स्वकाव्यं प्रस्तूय सर्वेषामपि आनंदं वर्धयन्तः श्रीमन्तः सुबोध भागवती महाभागाः येषाञ्च दिनचतुष्टयान्तरं जन्मदिनं भवति ते भोग अमृत महाभागा अमृतलाल भोगायत महाभागा पुनश्च दिनद्वयानन्तरम् अभिराज महाभागानामपि जन्मदिनं वर्तते पुनश्च जनवर्याः द्वितीय दिवसेपि तेषां जन्मदिनं वर्तते इत्यस्यां जन्मदिन परंपरायां सर्वेपि कवयितारः श्रोतारः सहृदया एतेभ्यः सर्वेभ्योऽपि पुनश्च अलूक्ष महाभागेभ्यः यदा ते वृत्तचिकित्सा कर्म विचिकित्सा वा स्यात् ये अलूक्षा ब्राह्मणा तादृशेभ्यः अलूक्षेभ्यः श्रीमद्भ्यः कुशाग्र महोदयेभ्यः ये सृग्विण्यः दंडक रूपया सृग्विण्यः सुवृत्तैः स्व अभिव्यक्तिं कृतवन्तः वत्स देशराज महोदयाः ये अस्य प्रकल्पस्य स्रष्टारः वर्तन्ते अस्मन् मित्रोत्तमाः आसरी महोदयाः डॉक्टर केदार नारायण जोशी महोदयः सपत्नीकाः आचार्य ते सर्वेपि ये अस्मिन् कार्यक्रमे उपस्थिता भवन्ति तेभ्यः सर्वेभ्योऽपि मदीया सादरं प्रणामाः निवेद्यन्ते। एकं पद्यं कवीनां कृते अहं भाति मे भारतम इत्यतः प्रस्तौमि। यत् कवीनांगणैरस्ति संशोभितं यत् कवीनांगणैरस्ति संशोभितं यच्च वैज्ञानिकानां गणैराजितं यस्य संगीतकारा जगद्विश्रुता भूतले भाति तन् मामकं भारतं भाति मे भारतं भाति मे भारतं भूतले भाति मे नारतं भारतम्। बुद्बुदा भानृपा यत्र यातालयम् बुद्बुदा भानृपा यत्र यातालयम् यत्र विद्वान् कविश्चामरो राजते यत्र चेष्टं यशो नैव देह प्रभा भूतले भाति तन् मामकं भारतं भाति मे भारतं भाति मे भारतं भूतले भाति मे नारतं भारतं। कविभ्यो नमः। अद्य तु अहं श्रोतृरूपेण उपस्थितः आसम्, भवद्भिः वक्तृरूपेणापि उपस्थापितः इति भवद्भ्यः भूयो भूयो मम शुभाशया धन्यवादः
कृतज्ञताञ्जलयः समर्प्यन्ते। अयं मे धन्यतावसरः यत् घण्टाद्वयान्तराले एव मया एते महाकवयः येषां श्रवणं दर्शनं साक्षात्कारं कृत्वा प्रतिक्षणं धन्यतामनुभवामि। मदीयः सौभाग्यातिशयः यत् कवीन् पश्यामि, कवीन् शृणोमि, सत्कवीन् वन्दामि वन्दे इति याः काश्चन त्रुटयः गद्गदस्खलत् वाचि सञ्जाताः आसां कृते पौनःपुन्येन क्षमां याचे। पुनश्च सायंकाले कवीनां दर्शनं विधाय आत्मानम् आत्मपरिवारं धन्यं विधाच्ये। परमेश्वराय भगवते साम्बशिवाय सश्रद्धं प्रणम्य स्ववाचम् उपसंहरामि। नमः सर्वेभ्यः भवद्भ्यः नमो नमः। नितान्तमनुगृहीताः स्मः औदार्यं भवतां भुवनत्रयेऽपि विदितम् इति विदितम् एव। एतस्मात् परं अध्यक्षीय भाषणार्थं मया अनुरुध्यन्ते डॉक्टर सुरेंद्र मोहन मिश्र महाभागाः एतस्य कविसमवायस्य मान्याः वदान्याः अध्यक्षाः डॉक्टर सुरेंद्र मोहन मिश्र महाभागाः। तान् अहं सप्रश्रयम् अनुरुध्ये अत्रागत्य अध्यक्षीयं वचः कुर्वन्तु इति। तन्नो ओम अहम श्रूये श्रूयन्ते भवन्तः। प्रणतोऽस्मि। ओम नारायण समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परंपरां वन्दे कवि परंपरां वन्दे विद्या परंपरां। जयन्ति ते सुकृतिनो रससिद्धाः कवीश्वराः नास्ति येषां यशः काये जरा मरणजं भयम्। सुगृहीत नामधेयाः कविपद्मश्रियाः नैकभाषा विद्वांसः अत्यन्तं विद्वत्परिवारे लब्धजन्मानः महाकवयः आचार्य रमाकान्त शुक्ल महोदयाः तेषामद्य पवित्र जन्मावसरे अयं समुपकल्पः कवि समवायः कवि पंडित समवायः अत्र राराजन्ते ये कवि विबुधश्रियः सर्वान् पितान् कृतकृत्यः प्रणामाञ्जलिं विनिवेदयामि। कुत्र वा न जायन्ते एते कविप्रवराः सम्पूर्णेऽपि विश्वस्मिन् विश्वे सम्पूर्ण भारते कुत्र तेषां कथा न जागर्ति। भाति मे भारतं निदर्शन स्वरूपं तेन भारतस्य आत्मा तैः यथा न्यगादि तथा भारतस्य श्रीः तेन विभूषिता भवति। एतेषां देववाणी परिषत् एतेषाम् अर्वाचीन संस्कृतम् एतेषां काव्यकथाः एतेषां सौहार्दम् एतेषां प्राकृतकाव्येषु भूयः ज्ञानम् एतेषां सर्वविध प्रकर्षाः ये सन्ति तत्सर्वस्य विषये आचार्य प्रवराः महाकवयः पद्मश्रियः अभिराज राजेन्द्र मिश्र महोदयाः तत्सर्वम् अत्र विवृतवन्तः। स्तोक शब्दैरपि अत्यंत गुणवत्तां येषां प्रख्यापितवन्तः अमेरिका देशस्थाः सुकवयः महापंडिताः आचार्य प्रवराः माधव देशपांडे महोदयाः एवञ्च स्वकविताभिः
आचार्य मनस्तोष भट्टाचार्य महोदयाः एतेपि तेषां गुणगानं कृतवन्तः। अन्येपि सुकवयः महाकवयः अत्र येषां विद्वन्मूर्तीनां कविपण्डितानां सम्मानम् आदाय स्वकविताः गद्यपद्यमयानि वाक्यानि च श्रावितवन्तः। एतेषां भूयो भूयः कार्तज्ञं वयं भजामः। अस्माकमपि कुरुक्षेत्र विश्वविद्यालयं बहुधा समागत्य, हरियाणा प्रान्तं बहुधा समागत्य एते स्ववचोभिः स्वकविताभिः मन्त्रमुग्धान् सर्वानपि अचिकीर्षन् तेषां चरणयोः अस्माकं प्रणाम ततयः। एकेन श्लोकेन सद्यो रचितेन तेषामत्र अहं कार्तज्ञं प्रकटयामि। अस्मिन् सुदिवसे पाण्डित्ये काव्यरागे तुलकृतिमहिता श्रीरमा कान्तशुक्लाः। पाण्डित्ये काव्यरागे तुलकृतिमहिता श्रीरमा कान्तशुक्लाः। शुक्लां कीर्तिं प्रतिष्ठां सततमभिनवां सेवमाना जयन्तीं। दैवी वाणी परिषद वदति विपुलभां पद्ममुग्धश्रियां तां। भूतिं यां सा वरेण्या जनिदिवसमये काव्यसंसद्यमेयां। सा भूतिः तेषां नितराम् अमेया वर्तते। अद्य तेषां पवित्र जनिदिवसे एतत् स्मरणीयं वर्तते। मम तत्र मनसि जातं रत्नत्रयं समाख्यातं। एतेषां परिवारे परिस्फुटं रत्नत्रयं उमाकान्त रमाकान्त विष्णुकान्त स्वरूपं तत्सर्वं वयं जानीम एव, किन्तु सा पवित्र सुजननी यस्याः कुक्षेः समुत्पन्नम् इदं रत्नत्रयं सा महोदधिः, सा भगवती गंगा, सा भगवती नर्मदा। नर्मदायाः स्तुतिस्तु इदानीं प्रकटीकृता अनिकेत महोदयेन, युवकविना अमेरिका विलसितेन। तत्र प्रायः 15 वर्षपूर्वं मातृसन्देशकाव्यं हृदयदूताख्यं किञ्चित् मया विरचितं। तत्तु समस्यापूर्तिरूपं वर्तते। महाकवि कालिदासस्य मेघसन्देशकाव्यस्य प्रतिपदं यद् प्रथमाक्षरं वर्तते तदेव आदाय मन्दाक्रान्ता छन्दसा इमानि वृत्तानि विरचितानि। आरम्भे तत्र अहं कानिचन पद्यानि श्रावयिष्यामि। मम अद्य प्रचक्षुः नास्ति, तर्हि कुत्रापि यदि कष्टं भवति पाठे श्रवणे च तर्हि कृपया तत्र क्षन्तव्योऽयं जनाः। हृदयदूतम् एतद् दूरस्थः पुत्रः स्वमातरं प्रति दूरस्थां अभिव्यनक्ति। तश्चिद्धीर स्वमहि जननी दूरगो दैवयोगात्। किंचित् किंस्वेच्छप्तः स्वमहसि जगत्युर्जितैः कर्मपाशैः। तस्थौ स्फुर्जज्जलधिवलये द्वीपदेशे मरेशे। स्मारं स्मारं जननी चरितं जन्मदात्री ह्यनन्याम्। तस्मिन् वैश्वानरगिरिमये सिन्धुबिन्दा विवार्ये। स्निग्धच्छाया हरित तानोपगूढे। गूढैश्वर्ये भरत वसति प्राप्तपूर्व प्रजाढ्ये। बाढ़ं गाढ़ं सरुज जरति जन्मदासा स्मृतास्यम्।
तस्यादर्शे द्विजशिशुमुखे खाद्यदा सावताम्बा वत्से स्निग्धं रसनघटनं धेनुरारादधानाम् अब्धौ अब्धौ तो आपने ना विद्रो शीत भुजी गीत पंक्ति समाता दिव्या रात्रा बोल दिया व शरदो हृद्य दीप्यमातानहं प्रत्यासन्ने नभसि शशिनः कृत्तिका त्यो न योगे श्यामा नीराजन महिमजे दीपपर्वण्य दूरे दूनः पान्थो द्रवित हृदयो दीन दीन स्वमातुः क्षेमं सौख्यं कुशल मचिराद वित्तु मंतर निदध्यौ धूम ज्योति शरीरमरुतां सन्निपाताः कमेघाः सद्यो वर्ष प्रशिथिलतनु मरेशेम हंसाद्यास्ते क्वखलु कुशला सूत्तरं दूरमाप्तुं वार्ता तां तथाप्तुं कथं नाम मेघः यश्च अचेतनः वर्तते कथं नाम घटिताः आगयति तत्र जातं मातर यनिमिषदृशा स्नेहसिक्तं जपन्त्यां जातः सद्यः स्मरति सुकृति सत्कृति साभिजात्यं पुत्रोऽन्य प्रणय हृदयो हारयिष्यन् स्वभावम् वैक उदित दूतमिक्षु स्वमन्तहं सन्तप्तानां तरण शरणं तन्वभासे विनीतो नीता तीत प्रियतम हृदय मातृवत्सल्य भावम् सख्ये तादृङ् मम जगति प्रीतिमान् कोऽपि चान्यो गर्भे व्यासे प्रिय सहचर तं विपन्नः अत्रैव तत्र विरमे वस्तुतः मम प्रचक्षुः नष्टं वर्तते कुत्रापि न दृश्यते तर्हि एतत् 115 पद्यैः मंदाक्रांता छन्दसि एकं दूतकाव्यं वर्तते हृदयदूतमिति मातृसन्देशाख्यं हृदयदूतं यस्या जनन्याः कुक्षौ एतद्रत्नत्रयम् एवं च सुगृहीत नामधेयो पुरुषः यतोहि तत्र स्याहि परत्रीह च शर्मणे एवं मुहूर्ताः एते महाकवयः महाविद्वांसः एते न केवलं देहल्याः न केवलं भारतस्य अपि च विश्वस्य अमोघरत्नानि विलसन्ति एतेषां कृते अहम् एतदेव प्रार्थये यत् प्रतिदिनं सन्ध्याकाले वयं तत्र भजामहे यत् अत्र आचार्य जोशी महोदयैः पूज्यैः तैः अत्र प्रतिपादितम् ओम उद्वयं तमसः परिश्य पश्यन्तमुत्तरं देवं देवत्रा सूर्यमगन्म ज्योतिरुत्तमम् ओम तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदशतं जीवेम शरदशतं शृणुयाम शरदशतं प्रब्रवाम शरदशतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात् आचार्य रामानुज महोदय 120 वर्षाणि सुंदर स्वास्थ्येन परम वैष्णवाः जीवनधारणं कृतवन्तः। अस्मिन्नपि कलिकाले अस्मिन्नपि घोर समये कोरोना पीडित समयेपि ये वृद्धाः ते सम्यक्तया योगक्षेमं दधानाः अस्माकं आदर्शभूताः अत्यन्तं दीर्घजीविनो भवन्तु। यतोहि एते ये निकषभूताः सन्ति वैदुष्यांबा कवितासु वा ते अत्यन्तं प्रशस्याः
नानादेशेषु जीवन्तः भारतीयाः भारतीयमूल्याः ये सन्ति तेषाम् अनेन व्याजेन अस्य महापुरुषस्य महाकवेः जन्मदिवसस्य व्याजेन तेषां समेषामपि वयं योगक्षेमं कामयामहे प्रार्थयामहे। भगवतः सवितुः यस्य सविता तस्य हृदयं गायत्री मन्त्रः। गायत्री एव अस्माकं मन्त्रशास्त्रस्य मूलभूतं, तदेव श्रीविद्यायाः अपि मूलभूतं। त्रितां भगवतीं गायत्रीं येषां कुशलक्षेमाय प्रार्थयमानः अहं स्ववचांसि विरमयामि। ओम शान्तिः शान्तिः शान्तिः। सर्वेषामपि समायोजकानाम् अस्माकं वत्सभूतस्य वत्सदेशराजशर्मणः अपि च अत्यन्तं सुन्दरतया कार्यक्रमस्य सञ्चालनं कृतवतां श्री सहदेव जोशी महोदयानां गुर्जरप्रान्तीयानां समेषामपि सुकवीनां महाकवीनां महाविदुषाम् अत्र अहं स्वपक्षतः सभापक्षतः पत्रकार्यपूर्वकं धन्यवादतिं वितरामि। ओम। अत्यन्तम् अनुभाविताः, धन्यवादाः, प्रणामाश्च। इतः परं साक्षात् आभारवोढुमहं संयोजकवर्यान् निवेदयामि। वत्सदेशराज शर्माणः। बोलो भाई भक्त जी। धन्यवादाः। अत्रैव अयं कार्यक्रमः पूर्णतां गच्छति। गुरवश्च शतायुषो जायन्ताम् इति समेषां गरीयस्यः भावनाः सन्ति। सर्वेभ्यः मह्यमयम् अवकाशः प्रदत्तः तदर्थं धन्यवादान् निवेद्य पुनश्च कार्तज्ञं प्रकटय्य सरस्वतीम् उपसञ्जिहीर्षे पूर्णतामन्त्रेण एतस्य कार्यक्रमस्य पूर्णतां वयं विदद्मः। तर्हि ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। सर्वेभ्यः सप्रश्रयं नमस्काराः। नमो भणितयः। प्रणाम। गुरु जी के श्री चरणों में सादर प्रणाम। आज बड़ा सौभाग्य रहा, आपके जन्म दिवस पर मुझे भी कविता पाठ करने का अवसर प्राप्त हुआ। मैं अत्यंत हृदय से आपके श्री चरणों में प्रणाम करता हूँ। अवसर मिला, आपके कवि साक्षात भी दर्शन करेंगे। वैसे तो देखते हैं फेसबुक पे, आप सबकी कविता देखते हैं, लेकिन आज थोड़े ही में सबके दर्शन कर लिए। ये तो कोरोना की मेहरबानी है कि इतने कवि यहाँ पे देखने को मिल गए साक्षात, वरना
तो एक एक कवि अपने में संस्था है, एक एक कवि पे 10-10, 20-20 तो पीएचडी हुए पढ़े। अभिराज जी पे जिन्हें 25 पीएचडी हुए, माधव जी पे कई, सब पे यानी पीएचडीओ की लाइन लगी हुई है, और वो सारे हमें यहाँ मिल गए देखने को। वत्स देशराज जी, आपने बड़ी कृपा की हमारे ऊपर, हम जैसों के ऊपर, कि इतने कवियों का अनुग्रह हमें इतनी जल्दी से सुगमता से मिला दिया। आपको भी प्रणाम, इन सभी कवियों को प्रणाम, और हम मिलते रहेंगे। बड़ा अच्छा लगा, आप सब लोगों का बहुत उत्कर्ष हो। हमारे अध्यक्ष जी, आपके साथ जितने भी कवि हैं उन सबको पुनः प्रणाम करते हैं। अभी मिलेंगे, दर्शन करेंगे। कोई गलती भूल चूक हुई सादर क्षमा प्रणाम, सादर प्रणाम।